शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदं तं भक्तानाम् एकदन्तमुपास्महे वागीसाद्यास्य मनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्या स्युः तं नमामि गजाननं शारदा शारदाम्भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिः सन्निधिं क्रियात् ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्गिरेवमुपास्महे कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं गोष्पदीकृतवारासिं असकीकृतराक्षसं रामायण महामालारत्नं वन्दे नीलात्मजम् अंजनानन्दनं वीरं जानकीशोकनाशनं कपीशम् अक्षहन्तारं वन्दे लङ्काभयङ्करम् आमिषीकृतमार्ताण्डं गोष्पदीकृतसागरं तृणीकृतदशग्रीवम् आञ्जनेयं नमाम्यहम् उल्लङ्घ्य सिन्धोः सलीलं यस्सोकवह्निञ्जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमणीयविग्रहम् पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि वैदेही सहितं सुरुद्रमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम् अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परं व्याख्यान्तं वरदादिभिः परिवृतं रामं भजे श्यामलं नमामि भूमिसुता पुरश्च हनुमान् पश्चात् सुमित्रासुतः शत्रुघ्नो भरतश्च पार्श्वतलयोः वायुव्याधिकोणेषु च सुग्रीवश्च विभीषणश्च युवराट् तारासुतो जाम्बवान् मध्ये नीलसरोजकोमलरुचिं रामं भजे श्यामलं माता रामो मत्पिता रामभद्रो भ्राता रामो मत्सखा राघवेशः सर्वस्वं मे रामचन्द्रो दयालुः नान्यं देवं नैव जाने न जाने नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः श्रीगुरुभ्यो नमः हरिः ओम् भित्त्वा तुतां गदां वाणी राघवो धर्मवत्सलः स्मयमानखरं वाक्यं संरब्धम् इदमब्रवीत् एतत्ते बलसर्वस्वं दर्शितं सा राक्षसाधमा शक्तिहीनतरो मत्तो वृथा त्वमवगर्जसि एषा बाणविनिर्भिन्ना गदा भूमितलङ्गता अभिधानप्रगल्भस्य तव प्रत्यरिघातिनी यत्त्वयोक्तं विनष्टानाम् अहमश्रुप्रमार्जनम् राक्षसानां करोमीति मिथ्या तदपि ते वचः नीचस्य क्षुद्रशीलस्य मिथ्यावृत्तस्य रक्षसः प्राणान् अपहरिष्यामि गरुत्मानमृतं यथा अद्य ते छिन्नकण्ठस्य पेन बुद्भुतभूषितं विदारितस्य मद्बाणैः महीपास्यति शोणितं सांसुरूषित सर्वाङ्गः स्रस्तन्यस्तभुजध्वजः स्वप्स्यते गां समालिङ्ग्य दुर्लभां प्रमदामिव प्रबुद्धनिद्रे सयिते त्वयि राक्षसपांसने भविष्यन्त्यशरण्यानां शरण्यादण्डका इमे जनस्थाने हतस्थाने तव राक्षसमुच्चरै निर्भया विचरिष्यन्ति सर्वतो मुनयो वने अद्य विप्रसरिष्यन्ति राक्षस्यो हतबान्धवाः बाष्पार्द्रवदनादीनां भयादन्यभयावहाः अद्य शोकरसज्ञास्ता भविष्यन्ति निरर्धकाः अनुरूपकुलाः पत्न्यो यासां त्वं परिरीदृशः नृशंस नीच क्रुद्रात्मन् नित्यं ब्राह्मणकण्टका यत्कृते शङ्कितैरग्नो मुनिभिः पाच्यते हविः तमेवमभिसंरब्धं ब्रुवाणं राघवं रणे खरो निर्भत्स्य मामासा रोषात्कर तरस्वनः दृढं खल्ववलिप्तोऽसि भयेष्वपि च निर्भयः वाच्यावाच्यं ततो हि त्वं मृत्युवस्यो न बुध्यते कालपाशपरिक्षिप्ता भवन्ति पुरुषा हि मे कार्याकार्यं न जानन्ति ते निरस्तषडिन्द्रियाः एवमुक्त्वा ततो रामं संरुध्य भृकुटीं ततः सददर्श महासालाम् अविदूरे निशाचरः
रणे प्रहरणस्यार्धे सर्वतो ह्यवलोकयन् सतमुत्पाटयामास सन्दस्य दशनच्छतं तं समुक्षिप्य बाहुभ्यां विनद्य च महाबलः राममुद्दिश्य चिक्षेप हस्तस्त्वमिति चाब्रवीत् तमापतन्तं बाणौघैः छित्त्वा रामप्रतापवान् रोषमाहारयत्तीव्रं निहन्तुं समरेखरं जातस्वेदस्ततो रामो रोषाद्रक्रान्तलोचनः निर्बिभेदसहस्रेण बाणानां समरेखरं तस्य बाणान्तराद्रक्तं बहुशुश्रावफेनिलं गिरे प्रसवनस्येव तोयधारा परिश्रवः विह्वलः सकृतो बाणैः करो रामेण संयुगे मत्तो रुधिरगन्धेन तमेवाभ्यद्रवद्रुतम् तमापतन्तं संरब्धं कृतास्तो रुधिराप्लुतम् अपासर्पत्प्रतिपदं किञ्चित् त्वरितविक्रमः ततः पावकसङ्कासं वधाय समरेशरं हरस्य रामो जग्राह ब्रह्मदण्डमिवापरं सतं दत्तं मघवता सुरराजेन धीमता सन्दधे चापि धर्मात्मा मुमोच च खरं प्रति सविमुक्तो महाबाणो निर्घात समनिस्वनः रामेण धनुरायम्य हरस्योरपि चापतत् सपपातखरो भूमौ दह्यमानसराग्निना रुद्रेणैव विनिर्दग्धः श्वेतारण्ये यथान्धकः सवृत्त इव वज्रेण फेनेन समुचिर्यथा बलोवेन्द्रासनिहतो निपपातः हतः खरः ततो राजयर्षः सर्वे सङ्गताः परमर्षयः सभाज्यमुदिता रामम् इदं वचनमब्रुवन् एतदर्थं महातेजा महेन्द्रः पाकशासनः शरभङ्गाश्रमं पुण्यम् आजगाम पुरन्दरः आनीतस्त्वमिमं देशम् उपायेन महर्षिभिः येषां वदार्धां क्रूराणां रक्षसां पापकर्मणां तदिदं न कृतं कार्यं त्वया दशरथात्मजा सुखं धर्मं चरिष्यन्ति दण्डकेषु महर्षयः एतस्मिन्नन्तरे देवाः चारणैः सह सङ्गताः दुन्दुभींश्चाभिनिघ्नन्तः पुष्पवर्षं समं ततः रामस्योपरि संहृष्टा ववृषुर्विस्मितास्तदा अर्धाधिकमुहूर्तेन रामेण निशितैः शरैः चतुर्दशसहस्राणि रक्षसां भीमकर्मणां खरदूषणमुख्यानां निहतानि महाहवे अहो बत महत्कर्म रामस्य विदितात्मनः अहो वीर्यमहोदाक्ष्यं विष्णोरिव हि दृश्यते इत्येवमुक्त्वा ते सर्वे ययुर्देवा यथागतम् एतस्मिन्नन्तरे वीरो लक्ष्मणः सह सीतया गिरिदुर्गाद्विनिष्क्रम्य संविवेशाश्रमं सुखी ततो रामस्तु विजयी पूज्यमानो महर्षिभिः प्रविवेशाश्रमं वीरो लक्ष्मणेनाभिपूजितः तं दृष्ट्वा शत्रुहन्तारं महर्षीणां सुखावहं बभूव हृष्टा वैदेही भर्तारं वरिषस्वजे मुदा परमया युक्ता दृष्ट्वा रक्षोगणान् हतान् रामं चैनाव्यधं दृष्ट्वा तुतोष जनकात्मजा ततस्तु तं राक्षससङ्गमर्दनं सभाज्यमानं मुदितैर्महर्षिभिः पुनः परिष्वज्य शशिप्रभानना बभूव हृष्टा जनकात्मजा तदा इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 30 सर्गः एतत्फलं रामचन्द्रार्पणमस्तु स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तु पौत्रिणः अधनाः सदनाः सन्तु जीवन्तु शरदां शतं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं प्रोक्तं महापातकनाशनं शृण्वन् रामायणं भक्त्या यप्पादं पदमेव वासयाति ब्रह्मणस्थानं ब्रह्मणा पूज्यते सदा रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय
रघुनाथाय नाथाय सीतायापतये नमः। मंगलं गोसलेन्द्राय महनीयगुणाब्धये चक्रवर्तितनूजाय सार्वभौमाय मंगलम्। वेदान्तवेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मंगलम्। विश्वामित्रान्तरङ्गाय मिथिलानगरीपतेः भाग्यानां परिपाकाय भव्यरूपाय मंगलम्। पितृभक्ताय सततं भ्रातृभिः सह सीतया नन्दिताखिललोकाय रामभद्राय मंगलम्। त्यक्तसाकेतवासाय चित्रकूटविहारिणे सेव्याय सर्वयमिनां धीरोदाराय मंगलम्। सौमित्रिनाथ चाणक्या चापबाणासिधारिणे संसेव्याय सदा भक्त्या स्वामिने मम मंगलम्। दण्डकारण्यवासाय खण्डितामरसत्रवे गृध्रराजाय भक्ताय मुक्तिदायास्तु मंगलम्। सादरं शबरीदत्तफलमूलाभिलाषणे सौलभ्यपरिपूर्णाय सत्त्वोद्रिक्ताय मंगलम्। हनुमत्समवेताय हरीसाभीष्टदायिने वालिप्रमदनायास्तु महाधीराय मंगलम्। श्रीमते रघुवीराय सेतूल्लङ्घितसन्धवे चितराक्षसराजाय रणधीराय मंगलम्। आसाद्य नगरीं दिव्याम् अभिषिक्ताय सीतया राजाधिराजराजाय रामभद्राय मंगलम्। मंगलाशासनपरैः मताचार्य पुरोगमैः सर्वैश्च पूर्वैराचार्ये सत्कृतायास्तु मंगलम्। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणाय समर्पयामि। यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव श्रीराघव नमोऽस्तु ते। आत्मा त्वं क्षित्यामतिः प्राणाः शरीरं गृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयो प्रदक्षिणविधिस्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं रामास्तु ते पूजनम्। ఏతత్ఫలం రామచంద్రార్పణమస్తు. సర్వే జన సుఖినో భవంతు. మన ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. హరి ఓం.